Shambhavaya cha mayo bhavaya cha nama Shankaraya cha mayaskaraya cha nama Shivaya cha shivataraya cha Nama Shambhavaya cha mayo bhavaya cha nama Shankaraya cha mayaskaraya cha nama Shivaya cha shivataraya cha Nama Shambhavaya cha mayo bhavaya cha nama Shankaraya cha mayaskaraya cha nama Shivaya cha shivataraya cha श्री शिव महिम्नः स्तोत्रम् पुष्पदन्त उवाच महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथ वाचः सर्व स्वमतिपरिणामावधिगृणन् ममाप्येष स्तोत्रे हरनिरपवाद परिकर अतीतः पन्थानं तव च महिमा वाङ्मनसयो अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोत्रव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं नीर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्त जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तं त्रिषु सुगुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयाम रमणिं विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः किमेह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यनवसरदुस्थो हतति यः कृतर्कोऽयं काश्चित् मुखरयति मोहाय जगतः अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किम् भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वं प्रत्यमरवर संशेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यां दृजुकुटिलनापथजुषां नृणामेको गम्य स्त्वमसि पयसामर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीय तव वरदतन्त्रोपकरणं सुरस्तां तां वृद्धिं दधति तु भवद्भो प्रणिहितां न हि स्वात्मा रामं
विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथन दैवी स्मित इव स्तुवन् जिह्मेमि त्वां न खलु ननु दृष्टा मुखरता। तवैश्वर्यं यत्नाद्यदुपरि विरञ्चीर्हरिरधः परिच्छेतुं व्याता वनिलमनलस्कन्धवपुषः। ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादासाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून भृतरणकण्डूपरवशान्। शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिराय स्वद्भक्ते स्त्रिपुरहर विस्फूर्जितमिदम्। अमुष्यत्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः। अलभ्यापाताले प्यलच सलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मूयति खलः। यद्रुद्धिं सुत्राम्णो वरदपरमोच्चैरपि सतिम् अधश्चक्रे बाणः परिजनविधेयत्रिभुवनः। न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनति। अकाण्डब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीद्य स्त्रिनयन विषं संहृतवतः। सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोपीश्लाद्यो भुवन भयभङ्गव्यसनिनः। असिद्धार्थानैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखः। सपश्यन्नीषत्वा मितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशिशुपथ्य परिभव। महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्य भुजपरिधरुग्ण ग्रहगणम्। मुहूर्ध्योर्दोस्थ्यं व्यात्यनिभृतजटाताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभुता। यद्व्यापीतार गणगुणितफेनोद्गमरुचिः प्रवाहो वारम्यः पृषतलघुद्रष्टः शिरसि ते। जगद्वीपाकारं
जलधिवलयं तेन कृतमिति अनेनैको नेयं कृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्को रथचरणपाणि शर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेये हि क्रीडन्त्यो न खलु परतन्त्रः प्रबुधियः हरिस्ते सहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषः त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतो सुप्ते जाग्रत् त्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वं सम्प्रेक्ष्य क्रतुषु फलदानं प्रतिभुवं श्रुतो श्रद्धां बद्ध्वा दृढपरिकरः कर्म सुजनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृतां ऋषीणामार्त्विजं शरणदसदस्यः सुरगणः क्रतुप्रंशस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमविचाराय हिमखः प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतां विरमयिषु मृष्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलापण्या शंसा द्रुतधनुषमह्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवि यमनिरतदेहार्धघटनात् अवेति त्वामब्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मर हर पिशाचा सहचरा चिताभस्मालेप स्रगपि नृकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि प्रत्यक्चित्ते सविधमविधायात्तमरुतः प्रहर्ष्यद्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदा लोक्याह्लादं रत इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोम त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणतां बिभ्रतिगिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि ॐ
त्रयीं तिस्रो वृत्ति स्त्रिभुवनमथो त्रीनपि सुराणि अकाराद्यैर्वर्णे स्त्रिभिरभिदधत्तीर्ण विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तव्यस्तं त्वां शरणद गृणात्योमिति पदं भवः शर्वो रुद्र पशुपतिरथोग्र सह महान् तथा भीमेशानां वितियदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहित नमस्योऽस्मि भवते निष्ठाय प्रियदवदविष्ठाय च नमः नमः क्षोदिष्ठाय स्मरहरमहेष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसिंहोल्लङ्घिनी शश्वद्रुद्धिः इति चकितममन्दीकृत्य मां भक्तिराधा वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखने पत्रमूर्वि लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं नयाति असुरसुरमनिन्द्रैरर्चितस्येन्दुमौलेः ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार अहरहरनवध्यं दुर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान् यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्ना परो देवो महिम्नो न परास्तुते अघोरान्ना परो मन्त्रो नास्ति तत्त्वं गुरो परं दीक्षादानं तपस्तीर्थं ज्ञानं योगादिका क्रिया महिम्न स्तव पाठस्य कलां नार्हन्ति षोडश कुसुमदशननामा सर्वगन्धर्वराजः शशिधरवरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षित् दिव्यदिव्यं महिम्नः सुरगुरुमपि पूज्य स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः
व्रजति शिव समीपं किन्नरैः स्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनुपम्यं मनोहारि सर्वमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रियतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रणितो भवति भूतपतिर्महेशः इति श्रीपुष्पदन्तविरचितं श्रीशिवमहिम्नः स्तोत्रं शिवार्पणमस्तु शिवार्पणमस्तु ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता ॐ त्र्यम्बकं यजामहे